सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ 32 कपिल उवाच अतयो गृहमेदीयान् धर्मानेवावसङ्गृहे काममर्थं च धर्मान् स्वान् दोग्धिभूयः पिपर्तितान् स चापि भगवद्धर्मात् काममूढः पराङ्मुखः यजते क्रतुभिर्देवान् पितॄंश्च श्रद्धयान्वितः तच्छ्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपाः पुनरेष्यति यथा चाहीन्द्रशय्यायां शेते अनन्तासनो हरिः तदा लोकालयं यान्ति तयेत् गृहमेदिनाम् ये स्वधर्मान् न दुह्यन्ति धीराः कामार्थहेतवे निस्सङ्गान्यस्तकर्माणः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ते यान्ति पुरुषं विश्वतोमुखं परावरेशं प्रकृतिम् अस्योत्पत्यन्तभावनं द्विपरार्धावसानेयः प्रलयो ब्रह्मणस्तु ते तावदध्यासते लोकं परस्य परचिन्तकाः क्ष्माम्भो नलानिलवियन्मन इन्द्रियार्थ भूतातिभिर्परिवृतं प्रतिसञ्जिहीर्षुः अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभूः एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रदानम् उपयान्त्यगताभिमानाः अत तं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी आद्यस्थिरचराणां यो वेदगर्भसहर्षिभिः योगेश्वरैर्कुमारात्यैः सिद्धैर्योगप्रवर्तकैः भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं स संसृत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ठ्यं च तेऽपि धर्मविनिर्मितं निषेव्य पुनरायान्ति गुणव्यतिकरे सति ये त्रिहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः रजसा कुण्ठमनसः कामात्मानो जितेन्द्रियाः पितॄन् यजन्त्यनुदिनं गृहेष्वभिरताशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथनीयोरो विक्रमस्य मधुद्विषः नूनं दैवेन विहता ये चाच्युतकथासुधां हित्वा शृण्वन्त्य सद्गाताः पुरीशमिव विद्भुजः दक्षिणेन पदार्यं नः पितृलोकं व्रजन्ति ते प्रजामनुप्रजायन्ते शंशानान्तक्रिया कृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पतन्ति विवशा देवैः
सद्यो विभ्रंशितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्टिनं तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजम् वासुदेवे भगवती भक्तियोगप्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनं यदास्य चित्तमर्थेषु समीष्विन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियमप्रियम् इत्युत स तथैवात्मनात्मानं निस्सङ्गं समदर्शनं हेयोपादेयरहितम् आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैः भगवान् एकैयते एतावान्येव योगेन समग्रेणेह योगिनः युज्यते अभिमतो ह्यर्थो यदसङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनैः इन्द्रियैर्ब्रह्म निर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यथा महानहं रूपः त्रिवृत्पञ्चविधस्वराट् एकादशविधस्तस्य वपुरण्डं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गो विरक्त्या परिपश्यति इत्येतत् कथितं गुर्वी ज्ञानं तद्ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्थो बहवच्छब्दलक्षणः यतेन्द्रियैः पृथग्द्वारैः अर्थो बहुगुणाश्रयः एको नान्येयते तद्वद् भगवान् शास्त्रवर्त्मभिः क्रियया क्रतुभिर्दानैः तपस्वाध्यायमर्शनैः आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेणोभयजिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येन दृढेन च ईयते भगवान् येभिः सगुणो निर्गुणस्वतृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधं कालस्य चाव्यक्तगतेः योऽन्तर्धावति जन्तुषु जीवस्य संसृतिर्बह्वीः अविद्या कर्म निर्मिताः यास्मङ्गप्रविशन्नात्मा न वेद गतिमात्मनः नैतत्कलायोपदिशेत् न विनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलपायोपदिशेत् न ग्रहारूढचेतसे न भक्ताय च मे जातो न मद्भक्तद्विषामपि श्रद्धदानाय भक्ताय विनीतायानसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय दीयतां निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः य इदं शृणुयादम्भ श्रद्धया पुरुषस्य कृते यो वाभिदत्ते मच्चित्तः सहेति पदवीं च मे। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 32 अथ
സർവത്ര ഗോവിന്ദ നാമ സങ്കീർത്തനം ഗോവിന്ദ ഗോവിന്ദ.